कोविड विषाणोः नूतन प्रकारस्य ओमिक्रॉन इत्यस्य प्रसारेण विवर्धमानानां चिन्तानां मध्ये समस्तदेशैः वैश्विकस्तरे प्रारब्धा सज्जता। यूरोपीयदेशैः प्रवर्तिता नूतनाः यात्राप्रतिबन्धाः। दक्षिण अफ्रीकीय राष्ट्रपतिना आपत् उपवेशनम् आकारितम्। कोरोना विषये प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः उच्चस्तरीय समीक्षा उपवेशनस्य अनन्तरं केन्द्रेण राज्यैः च संक्रमणं रोद्धुं दृढपादक्षेप उत्थापनम् आरब्धम्। विमानपत्तनेषु दृढ निरीक्षणस्य व्यवस्था प्रकल्पिता। आगामी सोमवासरात् प्रभृति प्रारभमाणं संसदः शीतकालिकसत्रम् आश्रित्य राजनीतिक गतिविधयः तीव्रीभूताः। सत्रस्य सुचारु सञ्चालनाय केन्द्रेण अद्य आकारितं सर्वदलीयम् उपवेशनम्। तमिलनाडु केरलयोः अतिवृष्टि तोयप्लवकारणेन जनजीवनं भृशं दुष्प्रभावितम्। ऋतुविज्ञान विभागेन आगामी दिवसद्वयाय तटीय जनपदेषु सुरक्षा सञ्चेतना प्रख्यापिता। ढाका आरक्षिबलेन 7 कोटि रूप्यकाणां भारतीय कपटमुद्राभिः साकम् एकं युगलं निगडीकृतम्। पाकिस्तानतः आनीताः एतासां मृषामुद्राणां बांग्लादेश मार्गेण भारतप्रेषणस्य षड्यन्त्रः आसीत्। अपि च क्रीडायां भारतस्य न्यूजीलैण्डस्य मध्ये कानपुरनगरे क्रीड्यमानस्य क्रिकेट निकषद्वन्द्वे चतुर्थदिनं रोमाञ्चकताम् आरोहति। तृतीये दिने भारतेन प्रथमे पर्याये 6 धावनाङ्कानाम् अग्रता अधिगता। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। अफ्रीकीय देशान् समेत्य कतिपय देशेषु उपलब्धस्य कोरोना विषाणोः नूतन प्रकारेण ओमिक्रॉन इत्यनेन समस्त विश्वस्य चिन्ता विवर्धिता अस्ति। भारते अधुना यावत् अस्य नूतन प्रकारस्य किमपि प्रकरणं सम्मुखं नागतम् अस्ति, किन्तु कोरोना विषाणोः नूतनः एषः उद्भवः भारते न भवतु एतदर्थं प्रशासनं नितान्तं सावधानं सचेतं च दृश्यते। अस्मिन् विषये प्रधानमन्त्री श्री नरेन्द्र मोदी ह्यः एकम् उच्चस्तरीयं समीक्षा उपवेशनम् अध्यक्षितवान्। सम्भावित संकटम् एतत् अपाकर्तुम् आवश्यकाः दिङ्निर्देशाः अपि प्रख्यापिताः सन्ति। प्रधानमन्त्रिणा मोदिना राज्याणि अपि अध्यर्थितानि यत् तानि सर्वसम्भवोपायान् कुर्युः। आरंभ से ही प्रधानमंत्री जी ने डे टू डे बेसिस पर स्वयं समीक्षा की है और यही कारण है कि कोविड के इस युद्ध में भारत की सफलता विश्व भर में अब कबूल की जा रही है और जिस प्रकार भारत ने सफलतापूर्वक मोदी जी के नेतृत्व में इस आपदा का सामना किया, उसके परिणाम स्वरूप आज भारत विश्व के प्रथम श्रेणी के देशों में आकर के खड़ा है। भारते अधुना यावत् कोरोना विषाणोः अस्य नूतन प्रकारस्य उद्भूतिः नैव जातास्ति, किन्तु केन्द्रेण समेत्य सर्वाणि राज्याणि अधुना आरभ्य एव सज्जतां कुर्वन्ति, येन अस्य भयङ्कर कोरोना प्रकारस्य भारतागमनं रोद्धुं शक्येत। कर्णाटक, उत्तराखण्ड, राजस्थानानि समेत्य भूरि राज्याणां मुख्यमन्त्रिभिः निज निज राज्येषु समीक्षा उपवेशनं कृत्वा विषाणोः एतत् प्रकारं नियन्त्रयितुम् उपायविधानस्य निर्देशाः प्रदत्ताः सन्ति। I have called all the experts, health department, disaster management department. We want to have a detailed and then we will formulate detailed precautionary measures. हमारा पूरा ध्यान है टेस्टिंग को लेकर भी और गाइडलाइन को लेकर भी। हम पूरी तरह से सजग हैं और हम कोशिश कर रहे हैं कि हर प्रकार से जो है उसको रोका जाएगा और जो भी जरूरी एहतियातन जो जरूरी इंतजाम है वो इंतजाम हम सब करेंगे। कोरोना विषये प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः उच्चस्तरीय समीक्षा उपवेशनस्य अनन्तरं केन्द्रेण राज्यैः च संक्रमणं रोद्धुं दृढपादक्षेप उत्थापनम् आरब्धम्। विमानपत्तनेषु दृढनिरीक्षणस्य व्यवस्था प्रकल्पिता।
देशे कोविड-रोधी सूच्यौषध वितरणाभियानस्य अन्तर्गतं साम्प्रतं यावत् 84,00,000 एकविंशत्यधिक-एककोटिमितेभ्यः जनेभ्यः सूच्यौषधानि वितरितानि सन्ति। स्वास्थ्यमन्त्रालयः प्रतिपादयति यत् ह्यः एव सायं यावत् 74,सहस्राधिक-370,00,000 सूच्यौषधानि वितरितानि। केन्द्रं राष्ट्रव्यापी सूच्यौषध वितरण अभियानस्य अन्तर्गतं राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च निःशुल्कं सूच्यौषधानि उपपादयति। प्रधानमन्त्री श्री नरेन्द्र मोदी द्वारा कृषि विधित्रयस्य प्रत्यावर्तनानन्तरं प्रशासनेन कृषकाणाम् एका अपरा अपि याचना अभिस्वीकृता अस्ति। सम्प्रति परालीति धान्यतृणां ज्वालनम् अपराधस्य श्रेणीतः विमुक्तीकृतमस्ति। तत्रैव प्रशासनेन MSP इति न्यूनतमसहयोगमूल्यविषये अपि सम्भाषणस्य सूचना साम्रेडिता अस्ति। मोदी प्रशासनेन निर्णीतम् अस्ति यत् संसदः सत्रस्य प्रथमे दिने एव कृषिविधित्रयस्य प्रत्यावर्तनसम्बद्धकार्यजातं करिष्यते। केन्द्रीय कृषिमन्त्री नरेन्द्र सिंह तोमरः उक्तवान् यत् प्रशासनेन परालीति धान्यतृणां प्रज्वालनम् अपराधमुक्तीकरणस्य याचना स्वीकृता अस्ति। संगठनों ने पराली जलाने पर किसानों पर क्रिमिनल ऑफेंस से उन्हें मुक्त किया जाए, यह मांग भी की थी। भारत सरकार ने इस मांग को भी मान लिया है। तमिलनाडुं समेत्य दक्षिणभारतस्य कतिपयराज्येषु वृष्टिजं कष्टम् अधुना अपि प्रवर्तते। यस्याः कारणेन एतेषु राज्येषु सामान्यजनजीवनं सविशेषं प्रभावितम् अस्ति। ऋतुप्रतिकूलवृष्टिकारणेन जनधनानाम् अपि अधिका क्षतिः जायते। वृष्टितः सञ्जातहानेः आकलनार्थं केन्द्रीयदलम् आन्ध्रप्रदेशस्य पर्यवेक्षणम् अपि अकरोत्। तत्रैव ऋतुविज्ञानविभागेन आगामि कतिपयदिनेषु अतः अपि वृष्टेः सम्भावना प्रकाशिता अस्ति। अत्रान्तरे मुख्यमन्त्री MK स्टालिनः राज्यपालेन RN रविणा साकं राजभवने सम्भाष्य तस्मै प्रशासनद्वारा विधीयमानानां जनोद्धारकार्याणां सूचनां प्रदत्तवान्। Cyclonic circulation over Comorin and adjoining Sri Lanka, extending up to 1.5 km above mean sea level, is still persisting in the same region. Under its influence, heavy to very heavy with isolated extreme heavy rainfall associated with the thunderstorm and lightning is likely over Thiruvallur and Ranipet districts. Heavy to very heavy rain is likely to occur at few places over Chennai, Kanjipuram, Chengalpattu, Viluppuram, Thiruvannamalai, Velur, Tirunelveli, Thuthukudi, Kanyakumari and Ramanathapuram districts. राष्ट्रपतिः श्रीरामनाथ कोविन्दः उक्तवान् यत् समस्तेऽपि देशे न्यायालयेषु लम्बितप्रकरणानां न्यूनीकरणस्य कृते सर्वे सम्बद्धपक्षाः सम्भूय कार्यम् आचरेयुः। सर्वोच्चन्यायालयस्य पक्षतः आयोजितस्य द्विदिवसीय संविधानदिवससमारोहस्य समापनस्य अवसरे राष्ट्रपतिना न्यायपालिकायाः विषये सामाजिकसञ्जालेषु अपमानजनकटिप्पणी अपि चिन्ताकरी प्रतिपादिता। राष्ट्रपतिः उक्तवान् यत् एतत् केवलं विवरणम् एव नास्ति, अपितु आर्थिकप्रगतौ विकासे चापि अस्य नकारात्मकः प्रभावः जायते। The issue of pendency has ramifications for economic growth and development too. It is high time all stakeholders find a way out by keeping national interest above all. Technology can be a great ally in this process. भारतस्य प्रधानन्यायाधीशेन न्यायमूर्तिना NV रमन्नावर्येण उक्तं यत् लम्बितप्रकरणानां कृते केवलं न्यायपालिकाम् एव दोषित्वेन प्रमाणयितुं न शक्यते। एतां समस्यां दूरीकर्तुं न्यायिक आधारभूतसंरचनायाम् अपि ध्यानं दातव्यं भविष्यति। Ultimately, the money or the funds sanctioned by the Government of India through central schemes has to reach and it has to spend. Unfortunately, some of the states has not giving their share of money as a contributing share, so no infrastructure schemes are taking up place. So this is the reason why I am strongly advocating for the National Judicial Infrastructure Corporation. I request once again, please consider this.
उत्तरप्रदेशस्य काश्यां भाजपादलेन जौनपुरस्य कार्यकर्तृभ्यः बूथ इति कुटीर कार्यक्रमस्य आयोजनं कृतं। प्रदेशे प्रवर्तमानं चतुर्थस्तरीयं बूथ कार्यक्रमं सम्बोधयन् रक्षामन्त्री राजनाथ सिंह उक्तवान् यत् उत्तरप्रदेशस्य आगामि विधानसभानिर्वाचनेषु भाजपादलं बहुमतेन साकं प्रशासनं नूनमेव रचयिष्यति। मेरा विश्वास पक्का हो गया है। उत्तर प्रदेश में भारतीय जनता पार्टी की 3/4 बहुमत से सरकार बनाने से अब दुनिया की कोई भी ताकत हमको रोक नहीं सकती। एतस्मिन् अवसरे उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथ उक्तवान् यत् भाजपा प्रशासनस्य विगत चतुर्वर्षाणां शासनकाले प्रदेशे एकोपि उपद्रवः नैव जातः, भ्रष्टाचारोऽपि नियन्त्रितः अस्ति, अराजकता च समाप्ता जातास्ति। आपने देखा होगा 4.5 वर्ष तक वे आस्था में खलल नहीं डाल पाए, प्रदेश में दंगा नहीं करा पाए, प्रदेश में अपहरण का उद्योग उनका जो चलता था वो पूरी तरह बंद हो गया, प्रदेश में अराजकता नहीं फैला पाए, बेईमानी और भ्रष्टाचार के रास्ते बंद हो गए, नौजवानों के साथ खिलवाड़ होना बंद हो गया, किसानों का शोषण बंद हुआ, बहन बेटियों की सुरक्षा के साथ खिलवाड़ करने की जिस तमन्ना के साथ वे कार्य करने के लिए आए थे, जब ये बंद हुआ तो स्वाभाविक एक परेशानी आज उनकी दिख रही है, जब वे चिन्ह को महिमान्वित करने का प्रयास कर रहे हैं। प्रधानमंत्री श्री नरेंद्र मोदी अद्य आकाशवाण्याः मन की बात कार्यक्रमे निज विचारान् सर्वसाधारणैः साकं विनिमयीकरिष्यति। एतद् हि मासिक रेडियो कार्यक्रमस्य 83तमं संस्करणं भविष्यति। आकाशवाणी दूरदर्शनयोः सर्वेषु सञ्जालेषु सर्वासु वाहिनीषु च एषः कार्यक्रमः श्रुतिगम्यः भविष्यति। मन की बात कार्यक्रमः आकाशवाणी समाचारस्य वेबफलकेषु न्यूज़ ऑन AIR ऐप् इति तन्त्रे चापि उपलब्धः भविष्यति। कर्णाटक साहित्य अकादेमी पुरस्कार कर्णाटक राज्योत्सव सम्मान कर्णाटक कलाश्री वेदभूषणं गमकरत्नाकरः विद्वन्मणिः चेत्यादिभिः भूरि सम्मानैः अलङ्कृतः प्रोफेसर KS नारायणाचार्यः दिवंगतः। दाक्षिणात्यः प्रोफेसर नारायणाचार्यः बहुभाषाकोविदः संस्कृतविद्वान् आसीत्। यः हि रामायणीयां रम्यां कथां महाभारतीयाख्यानानि च जनेभ्यः श्रावयति स्म। अस्य मनीषीमूर्धन्यस्य दिवंगमनेन संस्कृतजगते महती अपूर्णीया च क्षतिः जातास्ति। ढाका आरक्षिबलेन 7 कोटि रूप्यकाणां भारतीय कपटमुद्राभिः साकम् एकं युगलं निगडीकृतं। पाकिस्तानतः आनीताः एतासां मृषामुद्राणां बांग्लादेशमार्गेण भारतप्रेषणस्य षड्यन्त्रः आसीत्। भारतस्य न्यूजीलैण्डस्य मध्ये कानपुरनगरे क्रीड्यमानस्य क्रिकेट निकषद्वन्द्वे चतुर्थदिनं रोमाञ्चकताम् आरोहति। तृतीयदिने भारतेन प्रथमे पर्याये 60 धावनाङ्कानाम् अग्रता अधिगता। ध्यानास्पदम् अस्ति यत् प्रथम क्रिकेट निकषस्पर्धायाः तृतीयदिनस्य खेलसमाप्तिं यावत् भारतेन स्वीय द्वितीयपर्याये एकस्य क्रीडकस्य हानौ 14 धावनाङ्काः अर्जिताः आसन्। शुभमन गिलः 1 धावनाङ्कम् अर्जित्वा जेमिसनस्य कन्दुके क्रीडातः बहिर्भूतः। पुजारा 9 धावनाङ्केषु, मयंक अग्रवालश्च 4 धावनाङ्केषु क्रीडति स्म। प्रियाः दर्शकाः, डीडी न्यूज़ वाहिन्या साकं संयुक्ताः तिष्ठन्तु। अतः परं पुनः प्रसार्यते भवतां प्रिया वार्तावली इति संस्कृत साप्ताहिकी पत्रिका। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।